श्रीकीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानं ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढ सीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्फलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूणधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रः प्रियश्रुतिः घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः. Should I continue? Shall I continue? Anyone else is there? You can chant. Anyone else? Yeah. Vanita? Chaitanya has now raised her hands. I think she's ready to sing. Okay. Ma'am, can I read? Yeah, sure. Please. From Please continue. 11th, no, ma'am? From Sixth one. Jivha Vidyanidhi Patu. जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत् प्रभुः ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थ सर्वसिद्धयः
पञ्जरनामेधं यो रामकवचं स्मरेत् हताब्जः सर्वत्र लभते जयमङ्गलम् वान्यता स्वप्ने राम मिमां हर तथा लिखितवान्प्रतः प्रबुधो बुद्ध कौशिकः आरामः कल्पवृक्षाणां विरामः सकलपदाम् अभिरामः स्त्रीलोकानां राम श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीक्ष विशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तपसौ ब्रह्मचारिणौ पुत्रौ स्नैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसपानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तरौ त्रायेतां नो रघुत्तमौ सज्य धनुषा विष्णुस्पृ यासु निषङ्गसङ्गिनौ रक्षयाय मम राम लक्ष्मणावग्रतः पति सदैव गच्छताम्. Thank you very much, Chaitanya. It was very nice to hear you out. Anyone Ma'am, else? this is my first time. Sorry if I didn't know No, how no, to read. It's okay. It's okay. You did very well. You did very well. Thank you. No worries. Thank you. Thanks a lot. Anyone Thank you. else? Yes. Shall I continue? Sure, ma'am. सन्नद्धकवची खड्गी चापबाणधरो युवा गच्छन्मनोरथस्माकं रामपातु सलक्षणं रामो दाशरथिः शर्यो लक्ष्मणानुचरो बलिः काकत्सुः पुरुषः पूर्णः कौसल्येयो रघोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेया पराक्रमः इत्येतानि जपं नित्यं मद्भक्त्या श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयं रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाभिर्धिवैर्ते संसारिणो नरः रामः लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकत्सुं करुणार्णं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिः वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र शरणं शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वामी रामचन्द्रो दयाळुः नान्यं जाने नैव जाने न जाने. Thank you. Thank you very much, ma'am. Anyone else? I will go first. Okay. दक्षिणे लक्ष्मणो यस्य वामे च जनात्मजः पुरातमूर्तस्य तल्यं वन्दे रघुनन्दनं लोकाभिराणं रामं रघुनन्दनधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपत्ते
मनोजनं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठां वातात्मजं वानरयुद्धोमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाकं वन्दे वाल्मीकिकोकिलम् आपदामपहतं दातरं सर्वसम्पदं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजार्जुनं सुखसम्पदं तर्जनं यमदूतानं राम रामैकी गर्जनं राजमणिं सदा विजयते रामं रामेशं भजे रामेणाभिहत निशाचरं रामाय तस्मै नमः रामन्नाप्ति परायणं परतरं रामस्य दासोन्महं रामे चित्तलय सदा भवतु मे वो राम मामुद्धरः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने इति श्रीबुधकौशिक ऋषि विरचितं श्रीराम रक्षा स्तोत्र सम्पूर्णम्. Thank you very much, Divyashri. So we have completed the first half of this session, that is Ramaraksha Stotra. Moving on to now to Kanakadhara Stotra. Can we start? Is there anyone who can start this? I'll start. Yeah, sure. Once again. Charumati had given her name, no, Rohini, or she's not joining. She just messaged that she will not be joining. So let's all raise hands, whoever is ready to sing, and we will complete the Kanakadhara Stotra. Go ahead, Suprita. Shri Kanakadhara Stotram. Om. Okay, 5 shlokas each, or how is it? 10, Suprita. Okay. Angam harahe pulakapushanamashayanti bringanganeva mukula paranam tamalam angikritha kila vibhutirapangkalila mangalyatastu mama mangala devatayaha Mukta mahurvitatati vatane murarehe prematrapa pranihitani katha kathani mata trishor madhukariva mahodbaleya सामे श्रियं दिशतु सागरस्य सागरसम्भवायाः आमीलिताक्षमतिकम्यमुता मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनि कबक्ष्मनेत्रं भूतै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्दरे मधुजिदश्रितकौस्तुभेया हारावली वहरिनीलमयी विपाति कामप्रदा भगवतो अपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाल्पुताली ललितो रसिकैटपारेः तातरे स्फुरति या तडितङ्कनेव मातुः समस्तजगता महनीयमूर्तिः भद्राणि मे दिष्टु भार्गवनन्दनायाः प्राप्तं पदं प्रथमत खलु यत्प्रभवा माङ्गल्यबाजि मधुमातिनि मन्मदेन मय्यापते ततिह मन्त्रमीक्षणार्थं मन्दासनं च मकरालय कन्यकायाः विश्वमरेन्द्रपदविप्रमथानतक्षम् आनन्दहेतुरतिकं मुरविद्विषोभि ईशन्निशीततु मयि क्षणमीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिरायाः
इष्टाविशिष्टमतयोऽपि ययादयात्र दृष्ट्या द्रविष्टपपतं सुलभं लपन्ते दृष्टिप्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः तथ्याधयानुभवनोऽत्र विनाम्बुताराम् अस्मिन्न किञ्चन विहङ्कसि सौविषण्णे दुष्कर्म कर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः कीर्ते वदेति गरुडध्वज सुन्दरीति साकम्परीति शशिशेखरवल्लपति सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैककुरोस्तरुण्यै Thank you very much, Bala Suprita. Thanks a lot. Tejaswini, can you continue? Yeah, sure. Yeah. Can I let me know the number? 10 is over. Yeah, okay. श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गयुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु देवाधिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदायिनि विभावनि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये. Yes. Till 20, is it? Yeah. Yeah. Okay, the next slide I'll just read. I think you can complete Tejaswini. It's 22 slokas, right? Yeah, okay. The next slide, please. I'll just complete it. Divya? Just a minute, it's got stuck somewhere. Okay, that's fine. That's fine. No, the previous one. Previous slide, Divya. यत्कटाक्षसमुपासनविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानस्यै त्वां मुरारी हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनि विमलचारुजलप्लुताङ्घ्रिं प्रातर्नमामि जगतां जननीम् अशेष लोकाधिनाथ गृहिणीम् अमृताभिपुत्रीम् कमले कमलाक्षवल्लभे
त्वां करुणापूरतरङ्गितरङ्गपायै अवलोकया माम् अकिञ्चनानं प्रथमं प्राथमकृतिमं ध्ययायै स्तुवन्ति ये स्तुतिभिराम्भुरावाहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिक गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध भावितस्यः सुवर्ण धारस्तोत्रं यच्चङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत् इति श्रीमत्परमहंसपरिवाचकाचार्य श्रीगोविन्द भगवत्पूज्यपादशिष्य श्रीमच्छङ्कराचार्य विरचित क्रतुः कनकधरस्तोत्रं सम्पूर्णम्. Thank you. Thank you very much, Tejaswini, or all of you for chanting the entire Kanakadhara Stotra. Can we have one more round of Kanakadhara Stotra, Vidya? Yeah, we can do that. Yeah. Can anyone start? Rohini, I think you can only start. Okay. ध्यानं वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदति वदने मुरारेः प्रेमत्रपात्रपणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दिरावरदोदर सहोदरमिन्दिरायाः आमीलताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनन्ततन्त्रम् अकेकरस्थितकनिकपक्ष्मनेत्रम् भूत्यै भवेन्मन भुजङ्गशयाङ्गनायाः बाह्वान्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिलति तरोसि कैटभारेः धाराधरे स्फुरति या तटितङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावत् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्यद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्म अपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहाः इष्टाविशिष्टमतयोऽपि ययादयार्थ दृष्ट्यार्थिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकाम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायैः तस्मै नमस्त्रिभुवनैर्गुरोस्तरुण्यैः
Suprita, can you please continue? ऋत्यै नमोऽस्तु शुभकर्मफलप्रसूद्यै रत्यै नमोऽस्तु शुभकर्मफलप्रदायै शक्त्या नमोऽस्तु सुतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिपाननायै नमोऽस्तु दुग्धोदतिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सार्गायुधवल्लभायै नमोऽस्तु देवै भृकुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्ते कमलेक्षणायै नमोऽस्तु भूतै भुवनप्रसूद्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यतातविपवानि सरोरुहाक्षि त्वत्वन्तनानि दुरिताहरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्षसमुपासनावितः सेवकस्य सकलार्थसम्पतः सन्तनोति वशनाकमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखकन्तमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं तिक्कस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिति विमलचारु जलप्लुताङ्कीं प्रादर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहणीममृताप्तिपुत्रीं कमले कमलेक्षवल्लभे त्वं करुणापूरतरङ्गिरैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृतिमं दयायाः स्तुवन्ति ये स्तुतिपिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणातिका गुरुतरभाग्यकाकिनः भवन्ति ते भुवि बुधभाविदाशयायाः इति श्रीकनकदारस्तोत्रं सम्पूर्णम्। Thank you very much, Suprita. Vidya? Yes, Rohini. I think we Yeah, can. we have finished. Yeah, we have finished with the Ramaraksha twice and Kanakadara Stotra twice. Sure, sure. I think we can wrap up the session. Okay. I thank all the participants over here for being a part of this day-long sessions with Samskara Vriksham. And thank you, Vidya, for giving me an opportunity to be part of this and hosting this session. Thank you, everybody. Thanks a lot. We must thank you, Suprita. Thank you so much for taking this up. It's a huge responsibility. Thank you so much. Looking forward for everyone for the upcoming sessions. Next, we have Hanuman Chalisa chanting, followed by Rangoli competition for all the adults. We have mentioned adults because men and women both can participate. It's not only for women. So if you haven't registered also, do let us know. You can register now also. And let us all enjoy listening to Shlokas, drawing Rangoli. We will all enjoy in the next hour. All right. Namaskara. Sure. Thank you so much. Thank you, Suprita. Thank you. Thank you, everyone. Divya, thank you. Padmavati, thank you. Vanita, Shruti, Chaitanya, Divya, Soumya, thank you, everyone. Thank you. Thank you, ma'am. Thank you.